भाष्यं यद्यपि पूर्वमेव बहुभिः व्याख्यातः पूर्वं बुधैः तस्मिंस्तेऽपि तथापि मोहमगमन् यद्वादिवै मत्यतः अध्यासैकनिरूपणेन निखिलं भाष्यार्थमातन्वति स्वात्मानन्दविधायिनी च सुगमा व्याख्यानकेशां मुदे व्याख्यानकेशां मुदे। सुगमा ग्रंथः ग्रंथस्य नामधेयं सुगमा इति। श्रीचरणैः सद्गुरुपादैः प्रारम्भे श्लोकचतुष्टयं रचितमस्ति। एकं श्लोकं पठामि। भाष्यं यद्यपि पूर्णमेव बहुभिः व्याख्यातः पूर्वं बुधैः अस्मिंस्तेऽपि तथापि मोहमगमन् यद्वादिवैमत्यतः अध्यासैकनिरूपणेन निखिलं भाष्यार्थमातन्वति स्वात्मानन्दविधायिनी च सुगमा व्याख्यानकेशां मुदे इति प्रारम्भे। सुगमा इत्युक्ते कोऽर्थः स्त्रीलिङ्गशब्दः। सुगमा व्याख्या, सुगमः ग्रन्थः, सुगमं व्याख्यानमिति सर्वथा वक्तुं शक्यते। त्रिष्वपि लिङ्गेषु विशेषणानां गतिर्भवति। पुल्लिङ्गत्वे सति सुगमः ग्रन्थः, स्त्रीलिङ्गत्वे सति सुगमा व्याख्या, नपुंसकलिङ्गत्वे सति सुगमं पुस्तकं सुगमं व्याख्यानमिति। सुगमा व्याख्या अयं ग्रन्थः व्याख्यारूपः विद्यते। परमपूज्यैः श्री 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 सच्चिदानन्देन्द्र स्वामी पादैः रचिता एषा व्याख्या सुगमा इति। सुगमा इत्यस्य कोऽर्थः? सुगमा शब्दः ज्ञातः। सुगमा इत्युक्ते कोऽर्थः इत्युक्ते श्रीचरणाः एव लिखन्ति सुलभतया गमयति, सुष्ठु गमयति, सुखेन गमयति इति सुगमा। या व्याख्या यद्व्याख्यानं सुलभतया विषयान् गमयति ग्राहयति सा व्याख्या सुगमा इति। यदा व्याख्या इत्युच्यते तदा मूलग्रन्थः कः इति संशयः मनसि जायते। शङ्कराचार्यैः भाष्यं लिखितं। कस्य भाष्यं? भगवद्गीतायाः भाष्यं, ब्रह्मसूत्राणां भाष्यं, उपनिषदां भाष्यमिति। तथैव व्याख्या इत्युक्ते कस्य उपरि व्याख्या इति पृष्टे शङ्कर भगवत्पूज्यपादाचार्यैः रचितस्य शारीरिकमीमांसा भाष्यस्य उपोद्घाततया अथवा अवतरणिकतया पीठिकारूपेण रचितम् एकं भाष्यं विद्यते। तस्य भाष्यस्य नामधेयम् अध्यासभाष्यमिति। सम्यक् श्रूयतां स्मर्यतां च। अध्यासभाष्यम्। अध्यासभाष्यमिति भगवता शङ्कराचार्येण रचितं भाष्यम्। इदं भाष्यं कुत्र विद्यते इति पृष्टे शारीरिकमीमांसा भाष्यस्य प्रारम्भे विद्यते। ब्रह्मसूत्रभाष्यं, शारीरिकमीमांसा भाष्यं, वेदान्तमीमांसा भाष्यं, उत्तरमीमांसा भाष्यम् इति एतानि पदानि पर्यायपदानि। प्रप्रथमतः ब्रह्मसूत्राणि केन रचितानि? भगवता बादरायणेन आचार्येण। सर्वज्ञः भगवान् बादरायणः आचार्यः, भगवान् वेदव्यासः प्रप्रथमतः सूत्राणि रचितवान् अस्ति।
ತೇಷಾಂ ಸೂತ್ರಾಣಾಂ ನಾಮಧೇಯಂ ಶಾರೀರಿಕ ಮೀಮಾಂಸಾ ಸೂತ್ರಾಣಿ ಅಥವಾ ವೇದಾಂತ ಮೀಮಾಂಸಾ ಸೂತ್ರಾಣಿ ಅಥವಾ ಉತ್ತರ ಮೀಮಾಂಸಾ ಸೂತ್ರಾಣಿ ಅಥವಾ ಬ್ರಹ್ಮ ಸೂತ್ರಾಣಿ ಇತಿ ನಾಮಧೇಯಂ. ತಾನಿ ಸೂತ್ರಾಣಿ ಪಂಚಾಶತಿ ಅಧಿಕ ಪಂಚಶತಾನಿ ವಿದ್ಯಂತೆ. ತೇಷಾಂ ಸೂತ್ರಾಣಾಮುಪರಿ ಭಗವಾನ್ ಶಂಕರಃ ಸರ್ವಜ್ಞಃ ಸಾಕ್ಷಾತ್ ಪರಮೇಶ್ವರಸ್ಯ ಅಂಶಭೂತಃ ಮಹಾತ್ಮ ಯತಿ ಪುಂಗವಃ ಸ್ವೀಯಂ ಭಾಷ್ಯಂ ರಚಿತವಾನ್ ಅಸ್ತಿ. ತಸ್ಯ ಭಾಷ್ಯಸ್ಯ ನಾಮಧೇಯಂ ಬ್ರಹ್ಮಸೂತ್ರ ಶಾಂಕರ ಭಾಷ್ಯಂ ಅಥವಾ ಶಾಂಕರ ಬ್ರಹ್ಮಸೂತ್ರಮಿತಿ ನಾಮಧೇಯಂ. ತದ್ ಭಾಷ್ಯಂ ಪ್ರಸನ್ನಂ ಭವತಿ ಗಂಭೀರಂಚ ಭವತಿ. ಭಾಷ್ಯಂ ಪ್ರಸನ್ನ ಗಂಭೀರಮಿತಿ ವದಂತಿ. ಪ್ರಸನ್ನ ಗಂಭೀರ ರೂಪಂ ಭಾಷ್ಯಂ ಭಗವಾನ್ ಶಂಕರಃ ಏತೇಷಾಂ ಸೂತ್ರಾಣಾಮುಪರಿ ಲಿಖಿತವಾನ್ ಅಸ್ತಿ. ಇದಾनीं ಬ್ರಹ್ಮಸೂತ್ರ ಶಾಂಕರ ಭಾಷ್ಯಸ್ಯ ಉಪೋದ್ಘಾತತಯಾ ಪ್ರಾರಂಭೆ ಭಗವಾನ್ ಶಂಕರಃ ಕಾನಿಚನ ವಾಕ್ಯಾನಿ ಲಿಖತಿ. ಭಗವಾನ್ ಶಂಕರಃ ಲಿಖತಿ. ತೇಷಾಂ ವಾಕ್ಯಾನಾಂ ನಾಮಧೇಯಂ ಅಧ್ಯಾಸ ಭಾಷ್ಯಮಿತಿ. ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ನಾಮ ಭಗವತಾ ಶಂಕರಾಚಾರ್ಯೇಣ ಬ್ರಹ್ಮಸೂತ್ರ ಭಾಷ್ಯಸ್ಯ ಉಪೋದ್ಘಾತತಯಾ ರಚಿತೋ ಭಾಗಃ ಇತಿ ಸಮ್ಯಕ್ ಜ್ಞಾತವ್ಯಂ. ಇದಾनीं किं नाम अध्यास भाष्यम्? अध्यासस्य स्वरूपम्, अध्यासस्य लक्षणम्, अध्यासस्य पर्याय पदानि, अध्यासस्य कार्यम्, अध्यासस्य मूलम्, अध्यासस्य कृत्यम्, अध्यासस्य फलम्, अध्यास निवृत्तिः, अध्यास निवृत्तये ब्रह्मज्ञानं कथम् अपेक्षते, ब्रह्मज्ञानेन कथम् अध्यासः निवर्त्यते, ब्रह्मज्ञानं केषु ग्रन्थेषु उपदिष्टमस्ति इत्यादीनि अनेकानि विषयाणि इत्यादीन् अनेकान् विषयान् अत्र भगवान् शंकरः सम्यक्तया उपदिष्टवान् अस्ति. अतः अध्यास भाष्यं नाम अद्वैत वेदांत सिद्धान्ते अत्यंत श्रेष्ठो भागः. येन विदुषा येन साधकेन येन मुमुक्षुणा अध्यास भाष्यं न पठ्यते सः सम्यक् वेदांत सिद्धान्तं न जानाति. यहाँ साधकः अद्वैत शांकर वेदांत रहस्यं सम्यको ज्ञातुमिच्छति, सम्यको स्वरूपं ज्ञातुमिच्छति, अवश्यं तेन अध्यास भाष्यम् अध्येतव्यमेव इति अस्मद्गुरूणाम् अभिप्रायः. अध्यास भाष्यस्य स्थानम् अत्यन्त श्रेष्ठमस्ति. एतद् दृष्ट्वा अस्मद्गुरवः परम पूज्याः अध्यात्म प्रकाश कार्यालय संस्था स्थापकाः अभिनव शंकराः कन्नड शंकराः महात्मानः 96 वयसः ज्ञान वयसः विद्या वयसः बुद्धि वयसः आश्रम वयसः अनुभव वयसः महात्मानः श्री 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 सच्चिदानंदेन्द्र सरस्वती स्वामिनः एतस्य अध्यास भाष्यस्य उपरि अध्यास भाष्यस्य रहस्यं ज्ञापयितुं दर्शयितुम् एकां व्याख्यां लिखितवन्तः. इयं व्याख्या 55 अधिक 19तमे संवत्सरे गुरुचरणैः लिखिता. 1955 तस्मिन् संवत्सरे तदा सद्गुरूणां वयः 75 75 75तमे वयसि इयं व्याख्या सद्गुरुभिः लिखिता अस्ति. सुगमा इत्युक्ते कोऽर्थः? अध्यास भाष्यस्य अर्थः दुर्गमः. भाषा शैली
अत्यंत क्लिष्टा विद्यते। उदाहरणार्थम एवं प्रारभन्ते भगवन्तः शंकराचार्याः अध्यास भाष्यस्य प्रारम्भः एवं भवति। युष्मदस्मत् प्रत्यय गोचरयोः विषय विषयिणोः तमः प्रकाशवद्विरुद्ध स्वभावयोः इतरेतर भावानुपपत्तौ सिद्धायां तद्धर्माणामपि सुतराम् इतरेतर भावानुपपत्तिरित्यतः अस्मत् प्रत्यय गोचरे विषयिनि चिदात्मके युष्मत् प्रत्यय गोचरस्य विषयस्य तद्धर्माणां च अध्यासः तद्विपर्ययेण विषयिणः तद्धर्माणां च विषये अध्यासः मिथ्येति भवितुं युक्तम्। तथापि अन्योन्यस्मिन् अन्योन्यात्मकताम् अन्योन्यधर्मांशाध्यस्य इतरेतरा विवेकेन अत्यंत विविक्तयोः धर्मधर्मिणोः मिथ्याज्ञान निमित्तः सत्यानृते मिथुनीकृत्य अहमिदं ममेदम् इति नैसर्गिकोऽयं लोकव्यवहारः इति प्रप्रथमं वाक्यम्। एकं वाक्यम् इदम् अध्यासभाष्यस्य स्वरूपम्। अस्मिन् वाक्ये पठिते सति कस्य अर्थः संभवति, अर्थबोधो न भवति, न कस्याप्यर्थबोधो भवति। एतत् महद्वाक्यम्, अर्थगर्भितं वाक्यमेतत्। अतः श्रीचरणाः सद्गुरवः परमकारुण्यसिन्धवः अध्यासभाष्यं दृष्ट्वा अध्यासभाष्ये अनेके ज्ञातव्याः विषयाः सन्ति। अध्यासभाष्ये मुमुक्षूणाम् अनेके विषयाः ज्ञापिताः सन्ति। यदि सम्यक् अध्यासभाष्यं ज्ञायते तदा शाङ्कराद्वैत वेदान्त सिद्धान्तस्य रहस्यं ज्ञातं भवति इति मत्वा परमपूज्याः श्री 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 सच्चिदानन्देन्द्र सरस्वती स्वामिनः एकां सुन्दरीं श्रेष्ठां प्रधानभूतां व्याख्यां लिखितवन्तः। तस्याः व्याख्यायाः नामधेयं सुगमा। यद्यपि अध्यासभाष्य वाक्यानि कठिनानि विद्यन्ते, यद्यपि अध्यासभाष्यं क्लिष्टमिव ज्ञायते, तत् क्लिष्टं भाष्यं एषा सुगमा नाम्नी व्याख्या सुलभेन अर्थं गमयति। ये सुगमा नाम्नीं एतां व्याख्यां सुगमा नाम एतत् व्याख्यानं पठन्ति तेषां मनसि ओहो इदानीं मया अध्यासभाष्यस्य अर्थः सम्यक् ज्ञातः इति वदन्ति। तस्मात् हेतोः सुगमा इति श्रीचरणाः स्वव्याख्यायाः नामधेयं कृतवन्तः। अस्यां व्याख्यायां किं विद्यते इति पृष्टे अनेके विषयाः सन्ति। परमपूज्याः सद्गुरुपुङ्गवाः अस्यां सुगमाख्यायां व्याख्यायाम् अथवा सुगमा नाम्नि अस्मिन् ग्रन्थे अनेकान् विषयान् प्रदर्शितवन्तः सन्ति। उदाहरणार्थम् अध्यासस्य स्वरूपं किमर्थं भगवन्तः शङ्कराचार्याः प्रारम्भे सूत्राणां भाष्यं विहाय अध्यासभाष्यं लिखितवन्तः इति स्वयमेव शङ्काम् उत्थाप्य श्रीचरणाः उत्तरं ददति। बहुवचनं श्रीचरणाः सद्गुरवः उत्तरं ददति। अनेके विद्वांसः अत्र एकं प्रश्नं कुर्वन्ति। भगवान् शङ्करः अतिप्रसङ्गी कुत इत्युक्ते किमर्थं भगवान् शङ्करः प्रारम्भे अध्यासभाष्यं लिखितवान्? तस्य भाष्यस्य आवश्यकता नासीत् खलु। प्रथमं सूत्रं किम्? ओम अथातो ब्रह्म जिज्ञासा इति। अतः एतत् प्रथमं सूत्रं स्वीकृत्य अतः ब्रह्म जिज्ञासा इति त्रयाणां पदानां भाष्यं लिखितव्यमासीत् भगवता शङ्करेण। तद्विहाय
ಸಾಕ್ಷಾತ್ ಸೂತ್ರಸ್ಥ ಪದಾನಾಂ ವ್ಯಾಖ್ಯಾನಂ ಭಾಷ್ಯಂ ವಿಹಾಯ ಕಿಮರ್ಥಂ ಭಗವಾನ್ ಶಂಕರಃ ಸೂತ್ರಾತ್ ಅನ್ಯತೆ ಸೂತ್ರಾತ್ ಭಿನ್ನಂ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ಲಿಖಿತವಾನ್ ಇತಿ ಅನೇಕೆ ವಿದ್ವಾಂಸಾಃ ಮನ್ಯಂತೆ. ತಸ್ಯ ಪ್ರಶ್ನಸ್ಯ ತಸ್ಯ ಸಂಶಯಸ್ಯ ಅತ್ರ ವ್ಯಾಖ್ಯಾಯಾಂ ಶ್ರೀಚರಣಾಃ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ सरस्वती स्वामी पादाः लिखन्ति. इदानीमहं सुगमा ग्रन्थे सुगमा व्याख्यामेव पठामि. लिखन्ति श्रीचरणाः. भगवान् बादरायणः प्रारम्भे ओम नमो ब्रह्म विद्या संप्रदाय कर्तृभ्यो नमो महद्भ्यो नमो गुरुभ्यः सद्गुरूणां श्री श्री सच्चिदानंदेन्द्र सरस्वती स्वामी पादानां वाक्यानि एतानि. भगवान् बादरायणः वेदांत मीमांसाम् आरभमाणः ब्रह्मविदाप्नोति परं ब्रह्मविद् ब्रह्मैव भवति इत्यादि श्रुति समर्पितं निःश्रेयस प्रयोजनं ब्रह्मज्ञानं सपरिकरं निरूपयन् शास्त्रादौ सूत्रयामास. अथातो ब्रह्म जिज्ञासा इति सुलभतया अर्थबोधो भवति. एतद्वाक्यं सुगमायां विद्यते. श्रीचरणानां वाक्यम्. भगवान् बादरायणाचार्यः सूत्रकारः प्रारम्भे ओम अथातो ब्रह्म जिज्ञासा इति सूत्रं रचितवान्. किमर्थमिति पृष्टे ब्रह्मविदाप्नोति परमिति तैत्तिरीय श्रुतिः ब्रह्मविद् ब्रह्मैव भवति इति मुण्डक श्रुतिः. तासु श्रुतिषु यद् ब्रह्म विचारं विद्यते तं समर्पयितुं निःश्रेयस प्रयोजनं ब्रह्मज्ञानं ब्रह्मज्ञानादेव निःश्रेयसं भवति ब्रह्मज्ञानादेव मोक्षः लभ्यते इति दर्शयितुं शास्त्रादौ वेदांत मीमांसा शास्त्र प्रारंभे सूत्रयामास. कथम् अथातो ब्रह्म जिज्ञासा इति लिखित्वा परम पूज्याः श्रीचरणाः वदन्ति. अथ साधन चतुष्टय सम्पत्त्यनन्तरम् अथातो ब्रह्म जिज्ञासा इत्यस्य व्याख्यानम्. अतः ब्रह्मज्ञानादेव परम पुरुषार्थ प्राप्तिः इति श्रुति सिद्धत्वात् ब्रह्मणः वक्ष्यमाण लक्षणस्य जिज्ञासा कर्तव्या इति श्रीचरणानां वाक्यम्. अनन्तरं लिखन्ति श्रीचरणाः अत्र किमर्थं भगवान् शङ्करः अध्यासभाष्यं लिखितवान्. अध्यासभाष्य लेखने किं प्रयोजनं को वा हेतुः किं वा कारणं किम् उन्मत्त सदृशाः शंकराचार्याः नैव नैव शंकर भगवत् पूज्य पादाचार्याः सर्वज्ञ सदृशाः शंकर भगवत् पूज्य पादाचार्याः विदित सर्वशास्त्राः शंकर भगवत् पूज्य पादाचार्याः साक्षात् परमेश्वरस्य अंशभूताः अवतार पुरुषाः एते भगवत्पादाः शंकराचार्याः. किमर्थं सूत्राणाम् अर्थलेखनं विहाय प्रारम्भे किमर्थम् अध्यासभाष्यं लिखितवन्तः भगवन्तः शंकराचार्याः इति प्रश्नम् उत्थाप्य श्रीचरणाः अत्र लिखन्ति. ब्रह्मज्ञानेन मोक्षः लभ्यते इति भगवान् सूत्रकारः सूचितवान्. अत्र प्रश्नः ब्रह्मज्ञानेन किं प्रयोजनम् अज्ञान निवृत्तिः. ब्रह्मज्ञाने प्राप्ते सति अविद्या निवृत्तिर्भवति. अविद्या नाम का? अविद्यायाः स्वरूपं किम्? अविद्या अपि वर्तताम् ब्रह्मज्ञानमपि वर्तताम्. अविद्या विद्ये उभे अपि स एव वर्तेताम् वर्तताम् वर्तेताम् वर्तन्ताम् इति पृष्टे अद्य परम पूज्याः श्री श्री सच्चिदानंदेन्द्र सरस्वती स्वामी पादाः वदन्ति ततु नैव शक्यते. यत्र विद्या तत्र अविद्या नास्ति यत्र अविद्या तत्र विद्या नास्ति. कुतः?
ವಿದ್ಯಾ ವಿದ್ಯೆಯೋ ಪರಸ್ಪರ ವಿರುದ್ಧ ಸ್ವಭಾವತ್ವಾತ್ ತಮಃ ಪ್ರಕಾಶವತ್ ವಿರುದ್ಧ ಸ್ವಭಾವಯೋ ಇತಿ ಭಗವಾನ್ ಶಂಕರಃ ವದತಿ. ತರ್ಹಿ ಬ್ರಹ್ಮ ವಿದ್ಯಾ ಪ್ರಾಪ್ತ ಸಾಧನ ಚತುಷ್ಟಯ ಸಂಪನ್ನೇನ ತತ್ವ ಜಿಜ್ಞಾಸುನ ಬ್ರಹ್ಮ ವಿಚಾರೇ ಕೃತೆ ಸತಿ ಬ್ರಹ್ಮಜ್ಞಾನಂ ಜಾತಿಂ. ಅನೇನ ಬ್ರಹ್ಮಜ್ಞಾನೇನ ಜಾತೇನ ಕಿಂ ವಾ ಪ್ರಯೋಜನಮಿತಿ ಪೃಷ್ಟೇ ಅಜ್ಞಾನ ಹಾನಿರ್ಭವತಿ. ಪ್ರಕಾಶೇ ಆಗತೆ ಸತಿ ಕಿಂ ವಾ ಪ್ರಯೋಜನಂ ತಮೋ ನಿವೃತ್ತಿ ತಮಸಃ ನಿವೃತ್ತಿರ್ಭವತಿ ಖಲು ಅಂಧಕಾರಸ್ಯ ನಿವೃತ್ತಿ. ಯಥಾ ಸೂರ್ಯೋದಯೇ ಸತಿ ಸೂರ್ಯಪ್ರಕಾಶೇ ಆಗತೆ ಸತಿ ಅಂಧಕಾರಃ ನಿವರ್ತತೆ ತಥೈವ ಬ್ರಹ್ಮವಿದ್ಯಾಯಾಂ ಪ್ರಾಪ್ತಾಯಾಂ ಸತ್ಯಂ ಅವಿದ್ಯಾ ನಿವರ್ತತೆ. ಭವತು ಅವಿದ್ಯಾ ನಾಮ ಕಾ? ಕೀದೃಶಿ ಅವಿದ್ಯಾ? ಅವಿದ್ಯಾಯಾಃ ಸ್ವರೂಪಂ ಕಿಂ? ಅವಿದ್ಯಾಯಾಃ ಲಕ್ಷಣಂ ಕಿಂ? ಅವಿದ್ಯಾ ಕಥಮಸ್ತಿ? ಕಥಂ ವಾ ನಿವರ್ತತೆ? ಇತ್ಯಾದೀನ್ ಅನೇಕಾನ್ ಪ್ರಶ್ನಾನ್ ಉತ್ಥಾಪ್ಯ ಪ್ರಾರಂಭೆ ಅವತರಣಿಕಾಯಾಂ ಉಪೋದ್ಘಾತೆ ಭಗವಾನ್ ಶಂಕರಃ ಅಧ್ಯಾಸಭಾಷ್ಯಂ ಲಿಖಿತವಾನ್ ಇತಿ ಸುಗಮ ವ್ಯಾಖ್ಯಾಯಾಂ ಶ್ರೀಚರಣಃ ವದಂತಿ. ಅತ್ರ ಬ್ರಹ್ಮಜ್ಞಾನಾರ್ಥಂ ವಿಚಾರಃ ಕರಣೀಯಃ ಬ್ರಹ್ಮಜ್ಞಾನ ಪ್ರಾಪ್ತ್ಯರ್ಥಂ ಅಥಾತೋ ಬ್ರಹ್ಮ ಜಿಜ್ಞಾಸಾ ಇತಿ ಬ್ರಹ್ಮ ವಿಚಾರಃ ಕರ್ತವ್ಯಃ ಇತಿ ಮುಕ್ತ್ಯಾ ತಜ್ಞಾನಮೇವ ಪರಮ ಪುರುಷಾರ್ಥ ಪ್ರಾಪ್ತಿಂ ಪ್ರತಿ ಹೇತುತ್ವೇನ ಸೂಚಯನ್ ಬ್ರಹ್ಮಜ್ಞಾನಾದೇವ ಪರಮ ಪುರುಷಾರ್ಥಃ ಬ್ರಹ್ಮಜ್ಞಾನಾದೇವ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿ ಇತಿ ಸೂಚಯನ್ ಸೂತ್ರಕಾರಃ ಸ್ವಾತ್ಮಭೂತ ಬ್ರಹ್ಮ ಪ್ರಾಪ್ತಿರೇವ ಪರಮ ಪುರುಷಾರ್ಥಃ ತತ್ ಪ್ರಾಪ್ತಿಶ್ಚ ಮಿಥ್ಯಾಜ್ಞಾನ ವ್ಯವಧಾನ ನಿವರ್ಹಣ ದ್ವಾರ ಇತಿ ಅರ್ಥಾತ್ ಸೂಚಯತಿ. ನಾಮ ಯದಿ ಬ್ರಹ್ಮಜ್ಞಾನಂ ಪ್ರಾಪ್ತಂ ತೇನ ಬ್ರಹ್ಮಜ್ಞಾನೇನ ನಿವರ್ತ್ಯಮಾನಸ್ಯ ಅಧ್ಯಾಸಸ್ಯ ಅಜ್ಞಾನಸ್ಯ ಸ್ವರೂಪಂ ಕಿಮಿತಿ ಜ್ಞಾತವ್ಯಂ. ಅತಯೇವ ಭಗವಾನ್ ಶಂಕರಃ ಪ್ರಾರಂಭೆ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ಲಿಖಿತವಾನ್ ಇತಿ ಪರಮ ಪೂಜ್ಯಾಃ ಶ್ರೀ ಶ್ರೀ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ ಸರಸ್ವತಿ ಸ್ವಾಮಿಪಾದಾಃ ವದಂತಿ. ಇದಾನಿಂ ಅತ್ರ ಶ್ರೀಚರಣಾಃ ವದಂತಿ ಅಧ್ಯಾಸೋ ನಾಮ ಕಿಂ? ಭಗವಂತಃ ಶಂಕರಾಚಾರ್ಯಾಃ ಏವ ವದಂತಿ ಅಧ್ಯಾಸೋ ನಾಮ ಅತಸ್ಮಿನ್ ತದ್ಬುದ್ಧಿಃ ಅತಸ್ಮಿನ್ ವಸ್ತುನಿ ತದ್ಬುದ್ಧಿಃ ಯಾ ವಿದ್ಯತೆ ಸಾ ಏವ ಅವಿದ್ಯಾ ಸ ಏವ ಅಧ್ಯಾಸಃ ಇತಿ ವದಂತಿ. ಅತ್ರ ಶ್ರೀಚರಣಾಃ ವ್ಯಾಖ್ಯಾಯಾಂ ವದಂತಿ ಚಿದಾತ್ಮಾ ತಾವತ್ ಏಕಃ ಧರ್ಮೀ ಅನಾತ್ಮಾ ಚ ಅಪರಃ ತಯೋಃ ಇತರೇತರ ಅವಿವೇಕೋ ನಾಮ ಇತರಸ್ಮಾತ್ ಇತರಸ್ಯ ಯಃ ವಿವೇಕಃ ಏವಂ ಸ್ವಭಾವಃ ಚಿದಾತ್ಮಾ ತದ್ವಿರುದ್ಧ ಸ್ವಭಾವಶ್ಚ ಅನಾತ್ಮಾ ಇತಿ ವಿವಿಚ್ಯ ನಿರ್ಧಾರಣಂ ತದಭಾವಃ ಏವ ಅವಿದ್ಯಾ. ಅವಿದ್ಯಾ ನಾಮ ಕಿಂ? ಆತ್ಮಾನಾತ್ಮನೋಃ ಸ್ವರೂಪ ಅಜ್ಞಾನಮೇವ ಅವಿದ್ಯಾ. ಅಯಂ ಆತ್ಮ ಚಿದಾತ್ಮ ಅಯಂ ಅನಾತ್ಮ ಅಚಿದಾತ್ಮ. ಆತ್ಮಾ ತು ಸಚ್ಚಿದಾನಂದ ಸ್ವರೂಪಃ ಅನಾತ್ಮಸ್ತು ಅನಾತ್ಮಾಸ್ತು ವಿಷಯಭೂತಃ ಅನಾತ್ಮಾ ತು ಕೇವಲಂ ಜಡಾತ್ಮಕಃ ದೇಹಾದಿ. ದೇಹಃ ಅನಾತ್ಮಭೂತಃ ಆತ್ಮ ಚೈತನ್ಯಭೂತಃ ಇತಿ ನಿಶ್ಚಯ ಜ್ಞಾನಮೇವ ಜ್ಞಾನಂ. ಯದಾ ಏತಾದೃಶಂ ನಿಶ್ಚಯ ಜ್ಞಾನಂ ನಾಸ್ತಿ ತಸ್ಯ ನಾಮಧೇಯಂ ಅಜ್ಞಾನಮಿತಿ. ಅಜ್ಞಾನೇನ ಕಿಂ ಭವತಿ? ಮಿಥ್ಯಾಜ್ಞಾನಂ ಭವತಿ. ಯದಾ ದ್ವಯೋಃ ವಸ್ತುನೋಃ ದ್ವಯೋಃ ಪದಾರ್ಥಯೋಃ ಸಮ್ಯಕ್ ಜ್ಞಾನಂ ನ ಭವತಿ ತದಾ ಏಕಂ ಪದಾರ್ಥಂ ಅನ್ಯಥಾ ಮನ್ಯತೆ. ಉದಾಹರಣಾರ್ಥಂ ರಜ್ಜು ಸರ್ಪ ದೃಷ್ಟಾಂತ. ಸಾಯಂಕಾಲ ಸಮಯೇ ಮಾರ್ಗೆ ಗಚ್ಚನ್ನಸ್ತಿ ಏಕಃ ಪಾಂಥಃ. ಗಮನ ಸಮಯೇ
सः सर्पं दृष्टवान्। सर्पः सर्पः इति भ्रान्तः। कुतः सर्पः इति मन्यते इति चेत् तत्र विद्यमानां पारमार्थिकीं रज्जुम् अजानन् सर्पः इति मन्यते। यदा समीपं गत्वा पश्यति, ओहो इयं रज्जुः, इयं पुष्पमाला इति सम्यक् ज्ञाते सति सर्पभ्रान्तिः स्वयमेव निवर्तते। तथैव यदा आत्मानात्मविवेकः सञ्जायते, आत्मा नाम प्रत्यगात्मभूतः, आत्मा नाम साक्षिभूतः, आत्मा नाम सच्चिदानन्दस्वरूपः, आत्मा नाम कूटस्थनित्यस्वरूपः इति यदा ज्ञायते तदा देहादिषु अनात्मसु अहमिति अध्यासः नैव भवति इति वदन्ति। अनन्तरम् अध्यासस्य अनेकानि पर्यायपदानि वर्तन्ते इति श्रीचरणाः वदन्ति। अत्रैव भगवान् शङ्करोऽपि वदति, तमेतम् एवं लक्षणमध्यासं पण्डिताः अविद्या इति मन्यन्ते। अध्यासः अविद्या, अज्ञानं, ज्ञानाभावः इति एतानि सर्वाणि पदानि पर्यायपदानि भवन्ति। अविद्यया एव अज्ञानेनैव अध्यासेनैव बन्धः, अध्यासेनैव सुखदुःखे, अध्यासेनैव संसारः भवति। अध्यासे निवृत्ते सति अविद्यायां निवृत्तायां सत्यां स्वयमेव आत्मा प्रकाशते। सच्चिदानंद स्वरूपः अहमिति सम्यक् ज्ञायते। भवतु कथं एषः अध्यासः, कथं एषा अविद्या निवर्तते इति पृष्टे विद्यया। अत्र भगवान् शङ्करः वदति, तद्विवेकेन च वस्तुस्वरूपावधारणं विद्यामाहुः। विद्या नाम आत्मनः याथात्म्य ज्ञानम्। आत्मा यथा विद्यते तथैव ज्ञानं। विद्या विवेकः ज्ञानं सम्यक् ज्ञानं सम्यक् प्रत्ययः इति वदन्ति। अत्र भगवन्तः पूज्यपादाः सच्चिदानन्देन्द्र सरस्वती स्वामिपादाः सुगमा व्याख्यायां वदन्ति, अविद्यायाः सकाशात् विवेको नाम तद्वैपरीत्येन विभज्य ज्ञानम्। को नाम विवेकः? विद्या विद्ययोः विवेकः, आत्मानात्मनोः विवेकः, ज्ञानाज्ञानयोः विवेकः, आत्मा तथैव सत्यमिथ्ययोः विवेकः। विवेको नाम कोऽर्थः इति पृष्टे श्रीचरणाः व्याख्यायां लिखन्ति, अविद्यायाः सकाशात् विवेको नाम तद्वैपरीत्येन विभज्य ज्ञानम्। अयम् आत्मा, अयम् अनात्मा, अनात्मा नाम नाहम्, आत्मा नाम अहम्। कुतः अनात्मभूतः पदार्थः नाहमिति पृष्टे दृश्यत्वात्, विषयत्वात्, विकारित्वाच्च देहादिः अनात्मभूतः, प्रत्यगात्मा आत्मभूतः इति प्रत्यगात्मसकाशात् देहादीनां विभज्य ज्ञानं यत् स एव विवेकः इति। तस्याः अविद्यायाः विवेकः नेदं सम्यक् ज्ञानमिति विवेचनम्। इदानीं देहादिषु अनात्मसु अहमिति या बुद्धिर्विद्यते, यद् ज्ञानमस्ति एतत् न सम्यक् ज्ञानम्, किन्तु मिथ्याज्ञानम् इति ज्ञातव्यम्। इदं मिथ्याज्ञानं कथं वा निवर्तते, केन वा निवर्त्यते इति पृष्टे विद्यया, ब्रह्मविद्यया, आत्मविद्यया एव एतत् मिथ्याज्ञानं निवर्त्यते नान्येन। लिखन्ति श्रीचरणः, इदं सत्यम् इदं मिथ्या, अयमात्मा अयम् आत्मा अयमनात्मा इति विवेकाभावादेव एतयोः परस्परात्मतया परस्परधर्मवत्वं च प्रतीयते इति निश्चयं विद्यामाहुः।
श्रीचरणानां व्याख्यानम् अत्यंत सुंदरं विद्यते। इदं सत्यम्, इदम् आत्मतत्त्वं सत्यम्, इदं मिथ्या, देहादिः मिथ्याभूतः, अयम् आत्मा अहम् आत्मा अयम् अनात्मा इति विवेकाभावादेव हेतोः परस्परात्मतया परस्पर धर्मवत्वं च प्रतीयते। कुतः सर्वेपि जनाः अनात्मभूतं शरीरम् अहमिति मन्यन्ते। अहं सुब्राय शर्मा, अहं लक्ष्मी देवी, अहम् अस्य पुत्रः, अहम् अस्य माता इति किमर्थं जानन्ति इति पृष्टे विद्या अभावात्, विवेक अभावात्, विवेक अभावः एव मिथ्याज्ञानस्य हेतुः। यत्र यत्र द्वयोः पदार्थयोः विवेकः नास्ति तत्र अध्यासो भवति इति परमपूज्याः श्रीचरणाः वदन्ति। अतएव भगवान् शङ्करः प्रारम्भे अध्यासभाष्यं लिखितवान्। अनन्तरं श्रीचरणाः अत्र पीठिकाभागे वदन्ति प्रास्ताविकमिति। तत्र श्रीचरणानां वाक्यान्येव पठामि। सद्गुरुपुङ्गवाः श्रीचरणाः न केवलं श्रोत्रियाः ब्रह्मनिष्ठाः, न केवलं पण्डितोत्तमाः, किन्तु सर्वज्ञ सदृशास्ते। संस्कृत साहित्य संस्कृत पाण्डित्य विषये ते सिद्धास्ताः। यथा विदुषां मनसि अपि ग्रन्थावलोकनेन अर्थबोधो भवेत्, तथा अत्यंत सुसंस्कृत क्लिष्टायां भाषायां व्याख्यानं कृतवन्तः। इदानीं गुरुणा वाक्यमेव पठामि। कथं गुरवः लिखन्ति इति ज्ञायते। प्रास्ताविकं प्रारम्भे विद्यते। निश्चप्रचमिदं वेदान्त सिद्धान्त निष्णातानां महात्मनां यत् जाग्रत्स्वपि अन्वर्थ जगद्गुरु श्री शंकर भगवत्पादानुगृहीतेषु प्रस्थानत्रय भाष्येषु सर्व वेदांत तात्पर्य निर्णायकत्वेन मुमुक्षु मनश्चकोर चंद्रिकायमानेषु प्रसन्न गंभीरायां तदुपदेश गंगायां पूर्णामगाहं अलभमानैः कैश्चित् कापिल कानाद पातंजल आदि तंत्रांतरीय दर्शन संकरीकरण मलीम चित्तैः अन्यथा व्याख्यान चालित चित्तत्वात् कान्तिशीकतां प्राप्ताः मोमुष्यन्ते वेदांत बुभुत्सवः इति तामेतां जिज्ञासु चित्त दुरवस्थाम् आलक्ष्य अहं विवेकतः भाष्यकार आशय निर्धारणार्थं सर्वभाष्य दुर्ग प्रवेश मर्मस्थानीय शारीरिक मीमांसा भाष्योपोद्घात ग्रंथ ग्रंथ भेदन क्षमां सुगमां नाम्नीं व्याख्यां कतिपयायनेभ्यः इति लिखन्ति। एतेषु वाक्येषु पठितेषु परम पूज्यानां श्री श्री सच्चिदानंदेन्द्र सरस्वती स्वामी पादानां अभिप्रायः सम्यक् ज्ञायते। तथा च एतानि वाक्यानि सच्चिदानंदेन्द्र सद्गुरु पुंगवैः लिखितानि सन्ति। अत्यंत क्लिष्टानि विद्यन्ते। अयं ग्रन्थः सुगमाख्यः ग्रन्थः न केवलं व्याख्यान रूपः किन्तु संशोधनात्मकः ग्रन्थः। अध्यास भाष्यस्य उपरि के विद्वांसः व्याख्यानं कृतवन्तः ते कुत्र कुत्र भाष्यस्य तात्पर्यम् अन्यथा उक्तवन्तः इति सर्वं विषयं दर्शितवन्तः परमपूज्याः श्रीचरणाः। अनन्तरम् अत्र वदन्ति भगवद्भाष्यकार अभिमत वेदांत प्रक्रियायाः केन्द्रभूतोपदेशोऽयम्। भगवत्पादैः शंकराचार्यैः यत् अद्वैत सिद्धान्तम् उपदिष्टम्
तस्य अद्वैत सिद्धान्तस्य केन्द्रभूतः अयम् उपदेशः किं ततो इति पृष्टे इदं वाक्यं सद्गुरूणां वाक्यं प्रत्यस्तमित अशेष विशेषम् अवाङ्मनस गोचरं विश्वस्य आत्मभूतम् एकमेवाद्वितीयं स्वयं प्रकाशं वस्तु परमार्थ सत्यं तस्मिन् प्रमातृ प्रमाण प्रमेय विभक्तोऽयं प्रपञ्चः अविद्या परिकल्पितः इति अविद्यया एव भेददृष्टिः अविद्यया एव जीव परमात्मा द्वैतज्ञानम् अविद्यया एव परस्मिन् ब्रह्मणि प्रपञ्चदर्शनं परमार्थतस्तु एकदैवानुद्रष्टव्यं नेह नानास्ति किञ्चन इति परमार्थतः एकमेवाद्वितीयं ब्रह्म इत्येव सत्यम् अपितु अविद्यया तस्मिन् ब्रह्मणि अज्ञानिभिः अनेके धर्माः कल्पिताः सन्ति भवतु अविद्या नाम का कीदृशी अविद्या अविद्यायाः स्वरूपं किम् इति पृष्टे सा इयम् अविद्या अध्यासलक्षणा अविद्या नाम अध्यासः अध्यासः एव अविद्या अविद्या एव अज्ञानम् वृषारूपस्य अनात्मनः देह करण संघात लक्षणस्य अहंता ममता अभिमान गोचरत्वम् आपाद्य असंज्ञे अपि परमात्मनि मिथ्या प्रमातृतां कथयन्ति तयोः आत्मानात्मनोः इतरेतरत्वम् इतरेतर धर्मवत्वम् अध्यवसानात्मक मिथ्याज्ञानमात्र विग्रहः सचि कथं लिखन्ति श्रीचरणः वाक्यानि सुन्दराणि विद्यन्ते वाक्यानि बन्धुराणि विद्यन्ते श्रीचरणानां वाक्यानि अत्यन्त प्रसन्नानि विद्यन्ते अध्यासेन अथवा अविद्यया एव परस्मिन् परमार्थभूते ब्रह्मणि द्वैत प्रपञ्च भावना इदानीं वयं सर्वे प्रपञ्चं पश्यामः प्रपञ्चः सत्यभूतः इति वयं वदामः किं प्रपञ्चः परमार्थतः ब्रह्म भिन्नतया विद्यते नैव एकमेवाद्वितीयं ब्रह्म इति उपनिषत् वदति ब्रह्मैवेदमृतं पुरस्तात् ब्रह्म पश्चात् ब्रह्म दक्षिणतश्चोत्तरेण अधश्चोर्ध्वं च प्रसृतं ब्रह्मैवेदं विश्वमिदं वरिष्ठम् इति सिद्धान्तः सर्वं ब्रह्मैव अन्तः ब्रह्मैव बहिः ब्रह्मैव दक्षिणतः ब्रह्मैव वामतः ब्रह्मैव अधस्तात् ब्रह्मैव उपरि ब्रह्मैव वेदान्त सन्देशानुसारेण इदं सर्वं ब्रह्मस्वरूपमेव अपितु अस्माकं कथं ज्ञाय कथं दृश्यते अहं संसारी अयं प्रपञ्चः सत्यभूतः परमात्मा भिन्नः परमात्मा मत्तः अन्यः परमात्मा सर्वज्ञः सर्वशक्तः अहम् अल्पज्ञः अहं संसारी अहं जातः अहं मर्त्यः इत्येव सर्वो जन्तुः मन्यते अस्यैव नामधेयम् अज्ञानमिति अस्य अज्ञानस्य स्वरूपं किमिति पृष्टे विवेकज्ञानाभावादेव मिथ्याज्ञानं भवति इति दर्शयितुं मिथ्याज्ञानस्वरूपम् उपदेष्टुमेव अत्र भगवन्तः शङ्कराचार्याः अध्यासभाष्यं लिखितवन्तः इति श्रीचरणाः वदन्ति अनन्तरम् अत्र वदन्ति शङ्कराचार्याः तमेतं विद्याख्यम् आत्मानात्मनोः इतरेतराध्यासं पुरस्कृत्य सर्वे प्रमाण प्रमेय व्यवहाराः लौकिकाः वैदिकाश्च प्रवृत्ताः सर्वाणि च शास्त्राणि विधि प्रतिषेध मोक्ष पराणि इति भगवतः शङ्करस्य वाक्यं सर्वे व्यवहाराः अध्यासं पुरस्कृत्य प्रवर्तन्ते इति लिखन्ति शङ्कराचार्याः अत्र परमपूज्याः श्रीचरणाः वदन्ति यथा प्रमातॄणां प्रवृत्तयः
यथा च प्रमाणानां लौकिकानां प्रवृत्तयः एवमेव शास्त्रप्रवृत्तयः अपि अध्यासपूर्वका एव। अनेन वाक्येन पठितेन भयं भवति सर्वेषां, विशेषतः मीमांसकानां भयं भवति। अत्र सद्गुरवः वदन्ति यथा अज्ञानेनैव सामान्यलौकिकाः सर्वं व्यवहारं कुर्वन्ति, गृहनिर्माणं कुर्वन्ति, शाकादीन् आनीय पक्त्वा अनन्तरं भोजनं कुर्वन्ति, वस्त्रं धारयन्ति, स्नानादिकं लौकिकव्यवहारः। एते सर्वेपि लौकिकाः व्यवहाराः अध्यास पुरस्सराः इति। एवमेव शास्त्रीयव्यवहाराः अपि। अहं ब्राह्मणः, अहं वैदिकः, अहं सोमयाजी, अहम् अवधानी, अहम् इदानीं सदाचार संपन्नः, इदानीं प्रत्यहं यज्ञयागादनुष्ठानं करोमि इति यः मन्यते सोऽपि अज्ञानी एव। श्रीचरणानां व्याख्यानमेतत्। यथा प्रमातॄणां प्रवृत्तयः अहं प्रमाता, अहं ज्ञाता इति मत्वा यथा सर्वाः प्रवृत्तयः अध्यासं पुरस्कृत्य प्रवृत्ताः, यथा च लौकिकानां प्रमाणानां प्रवृत्तयः इदं चक्षुः, इदं श्रोत्रम्, इदं मनः, अनेन मनसा अहं सुखं दुःखं च अनुभवामि, चक्षुषा पश्यामि इति कार्यकरणव्यापाराः सर्वे अपि अध्यासं पुरस्कृत्यैव। एवमेव सद्गुरुपुङ्गवाः श्रीचरणाः लिखन्ति शास्त्रप्रवृत्तयोऽपि। अस्मिन् दिने एकादशी, अस्मिन् दिने अमावास्या, अस्मिन् दिने पूर्णिमा, अस्मिन् दिने अष्टमी तिथि, अहं ब्राह्मणः, अहं गृहस्थः, मया सद्याज्यानुष्ठानं कर्तव्यम् इत्यादीनि लौकिकान्यपि सर्वाणि अध्यासं पुरस्कृत्यैव प्रवर्तन्ते इति श्रीचरणाः वदन्ति। न तु शास्त्राणां वेदवाक्यरूपाणाम् अपौरुषेयत्वादि हेतुविशेषात् अन्यादृशी प्रवृत्तिर्भवति इत्यभिप्रायः। सुन्दरवाक्यमेतत्। केचित् जनाः मन्यन्ते लौकिकानां सामान्यप्राकृतानां जनानां व्यवहाराः अविद्यापुरस्सराः भवन्तम्, अपि तु वैदिकव्यवहाराः, शास्त्रीयव्यवहाराः, यज्ञयागादिव्यवहाराः कथं वा भोः अध्यासपुरस्सराः भवितुमर्हन्ति? किं विशेषो नास्ति इति पृष्टे विशेषो नास्ति। यथा पश्वादीनां व्यवहाराः, यथा लौकिकजनानां व्यवहाराः, यथा संसारिणां व्यवहाराः अध्यासं पुरस्कृत्य प्रवृत्ताः, तथैव शास्त्रोक्त श्रौतस्मार्थ कर्म व्यवहाराः अपि अध्यासमेव पुरस्कृत्य प्रवृत्ताः इति श्रीचरणाः अस्यां सुगमाख्यायां व्याख्यायां लिखन्ति। न कोऽपि भेदः, उभयोरपि व्यवहारयोः अध्यासपुरस्सरत्वं समानं, नैव भेदः नैव विशेषः इति उदाहरणमिच्छामि। एकस्मिन् स्वप्ने एकस्य पुरुषस्य कोटि रूप्यकाणि प्राप्तानि, तथा तेनैव पुरुषेण एकः प्राचीनः घटः प्राप्तः, प्राचीनः घटः प्राप्तः। प्राचीनस्य घटस्य 5 रूप्यकाणि भवन्ति, प्राचीनस्य घटस्य रूप्यकद्वयं भवति। कोटि रूप्यक संभावितानि वस्तूनि, अनेक रत्नमाला अथवा वज्रहारः लब्धः। इदानीं स्वप्ने वज्रहारः श्रेष्ठः कोटि रूप्य मौल्यकः, घटः अथवा घटः अल्पमौल्यकः। यदा स्वप्नात् उत्थितो भवति अनादिमायया सुप्तः, यदा जीवः प्रबुध्यते अयम् अनिद्रमस्वप्नम् अद्वैतं बुध्यते तदा इति
यथा स्वप्नातो उत्थितः जागृति आगतः तदा मन्यते वज्रहारः घटः घटः सर्वेपि त्रयः पदार्थाः समानाः। सत्यं वा? तत्र स्वप्ने दृष्टं रत्नं, स्वप्ने दृष्टं सौवर्णमाभरणं, स्वप्ने दृष्टः घटः यथा सर्वमपि अनृतमेव, सर्वमपि मिथ्याज्ञानकल्पितमेव, सर्वमपि मनस्सङ्कल्पितमेव। एवमेव ब्रह्मज्ञानोदयानन्तरम् अविद्यायां निवृत्तायां सत्यां सर्वे व्यवहाराः निवर्तिता भवन्ति। यद्यपि ब्रह्मज्ञानी सर्वान् व्यवहारान् कुर्वन्निव दृश्यते तथापि तेषु व्यवहारेषु तस्य सत्यत्वबुद्धिः नास्ति इति वदन्ति। अध्यासकर्ता एव पुरुषः, श्रीचरणानां वाक्यमेतत्। अध्यासकर्ता एव पुरुषः अधिक्रियते शास्त्रोक्त साधनेषु। कथं वर्तते वाक्यं? शास्त्रोक्त साधनेषु, शास्त्रेषु यानि यानि साधनानि विहितानि सन्ति, संध्यावन्दनं, जपः, देवपूजा, श्राद्धकरणं, तथा अतिथिसेवा, यज्ञः, यागः, होमः, हवनम् इत्यादीनि साधनम्। एतानि सर्वाणि साधनानि अध्यासकर्ता एव पुरुषः अधिक्रियते। यः अध्यासकर्ता, अहं मनुष्यः, अहं गृहस्थः, अहं स्मार्तः, अहं ब्राह्मणः इति यः मन्यते सः अज्ञानी खलु, सः अविद्यावान् खलु। कुतः? सः परमार्थतः ब्रह्मस्वरूप एव। उपनिषदो उद्घोषयति ऐतदात्ममिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति। यदा आत्मानं सत्स्वरूपम्, आत्मानं सच्चिदानंद स्वरूपं न जानाति सः अज्ञः। अज्ञस्य अवश्यमेव सर्वे व्यवहाराः सत्यत्वेन प्रतिभासन्ते, अपि तु सः व्यवहारः अध्यासपुरस्सर एव। अध्यासं समाश्रित्यैव, सुगमवाक्यमेतत्। अध्यासं समाश्रित्यैव च साध्य साधन बंध मोक्ष आदि पदार्थान् प्रतिपादयन्ति शास्त्राणि। श्रीचरणानां वाक्यमेतत्। साध्य साधन संबंधः, ब्रह्मज्ञानं साधनं, मोक्षः साध्यः, बन्ध मोक्ष। इदानीमहं बद्धः अस्मि, बन्धः अस्ति, बन्धः अपनेतव्यः, बन्ध अपनयनानन्तरं मोक्षः लभ्यते, मोक्षः मया प्राप्यः इत्यादि व्यवहारः अपि अध्यासं समाश्रित्यैव प्रवृत्ताः शास्त्राणि प्रवर्तन्ते, न तु वस्तुसन्त एव पदार्थाः। राम राम। वस्तुसन्तः, वस्तुसन्तः एते पदार्थाः परमार्थतः सन्ति वा? परमार्थतः बन्धः अस्ति वा? परमार्थतः अविद्या अस्ति वा? परमार्थतः गुरुः अस्ति वा? परमार्थतः शिष्यः इत्यस्ति वा? नैव। सर्वं ब्रह्मैव। यदा सर्वं ब्रह्मैव इति न जानाति तत्रैव अविद्या वर्तते। अतः अविद्या एव सर्वे व्यवहाराः। लौकिकाः व्यवहाराः अध्यासं पुरस्कृत्य प्रवर्तन्ते, वैदिकाः व्यवहाराः अध्यासं पुरस्कृत्यैव प्रवृत्ताः। तथैव वेदांत व्यवहाराः अपि अध्यासं पुरस्कृत्यैव प्रवृत्ताः इति वदन्ति। कुत इति चेत् उक्तं हि अभियुक्तैः गौडपादाचार्यैः। तर्हि परमार्थः कः इति पृष्टे न निरोधो न चोत्पत्तिः न बद्धो न च साधकः न मुमुक्षुर्न वै मुक्तः इत्येषा परमार्थता। का परमार्थता?
परमार्थ स्वरूपं किं निज स्वरूपं किम् इति पृष्टे सर्वं ब्रह्मैव पुरुष एवेदं विश्वं तपो कर्म सर्वावृतम् एतद्यो वेदनेतं गुहायां स्वविद्या ग्रन्थं विचि सर्वम् आत्मस्वरूपं सर्वं ब्रह्मस्वरूपमेव इति यदा जानाति तदा अज्ञानं निवर्तते। अज्ञानं नाम किं? ब्रह्मज्ञानेन निरस्यमानम् अज्ञानं किमिति पृष्टे तत् दर्शयितुमेव अध्यासभाष्यं भगवता शङ्करेण लिखितमस्ति। अनन्तरं श्रीचरणाः वदन्ति सर्वलोकप्रत्यक्षः इति अध्यासस्य सर्वानुभवसिद्धत्वात् तत्र प्रमाणान्वेषण व्यर्थप्रयास। अध्यास स्वरूपे प्रमाणानि नापेक्षन्ते। अध्यासः अस्ति इत्यत्र किं प्रमाणं किं प्रत्यक्षम् अथवा अनुमानम् अथवा शास्त्रमिति न प्रष्टव्यम्। कुतः? अध्यासेनैव सर्वेषां प्रमाणानाम् अस्तित्वम्। यावत् पर्यन्तम् अविद्या विद्यते यावत् पर्यन्तम् अध्यासः अस्ति तावत् पर्यन्तमपि प्रमात्र प्रमाण प्रमेय व्यवहाराः सम्भवन्ति। स च अध्यासं विना नोपपद्यते इति दर्शितम्। अतएव एतादृशम् अध्यासं दूरीकर्तुमेव ब्रह्मज्ञानं प्राप्तव्यम्। भवतु कथं ब्रह्मज्ञानं प्राप्तव्यम् इति पृष्टे अत्र भगवान् शङ्करः वदति एवमयमनादिरनन्तः नैसर्गिकोऽध्यासः मिथ्याप्रत्ययरूपः कर्तृत्व भोक्तृत्व प्रवर्तकः इत्युक्त्वा अस्यानर्थहेतोः प्रहाणाय आत्मैकत्वविद्या प्रतिपत्तये सर्वे वेदान्ताः आरभ्यन्ते। सर्वेषां वेदान्तानां प्रवृत्तौ को वा हेतुः इति पृष्टे ब्रह्मज्ञानमुपदिश्य ब्रह्मविद्योपदेशपूर्वकं सर्व अनर्थहेतुभूत अध्यासस्य निवृत्त्यर्थमेव सर्वेषां वेदान्तानां प्रवृत्तिः इति वदन्ति। अत्र गुरुणा वाक्यमेव पठामि। तदेवं सर्वेपि वेदान्ताः ईशा केन कठ प्रश्न मुंडक मांडूक्य ऐतरेय तैतरेय छांदोग्य बृहदारण्यकादयः सर्वेपि वेदान्ताः आत्मैकत्व विद्या प्रतिपत्तये आरभ्यन्ते। श्रीचरणानां सद्गुरूणां वाक्यमेतत्। विद्यायाश्च फलं यदा ब्रह्म विद्या प्राप्यते किं प्रयोजनं? ब्रह्म विद्यायाम् आत्मविद्यायां प्राप्तायां सत्यां किं फलमिति पृष्टे संसार अनर्थ हेतोः अविद्यायाः प्रहाणम्। संसारस्य दुःखस्य अनर्थ रूपस्य प्रहाणमेव अविद्यायाः प्रहाणमेव फलम्। यदा साधन चतुष्टय संपन्नेन मुमुक्षुणा सद्गुरु सन्निधौ वेदान्तोपदेशाः सम्यक् श्रूयन्ते। वेदान्तोपदेश श्रवणानन्तरं सः मननं निधिध्यासनं करोति। तस्य मनसि आत्मज्ञानोदयः भवति। आत्मज्ञानोदये सति आत्मज्ञानस्य विरुद्धभूता अविद्या स्वयमेव निवर्तते। यदा अविद्या निवृत्ता भवति सः कृतकृत्यो भवति। अविद्यायां निवृत्तायां सत्यां सः मुक्तो भवति इत्युद्देशेन अत्र भगवान् शङ्करः प्रारम्भे अध्यासभाष्यं लिखितवान् अस्ति। तदेतदुभयमत्र शारीरिकमीमांसायां न्यायतः निर्णेष्यते इति सूचितम्। अत्र च विद्यया प्रहातव्यत्वेन सूत्रिता या इयम् अविद्या विद्यया ब्रह्मविद्यया प्रहातव्यत्वेन नाशयितव्यत्वेन सूत्रिता सूचिता या अविद्या विद्यते सा सत्यान्ततयोः आत्मानात्मनोः अन्योन्य अध्यास रूपा एव। विद्या च आत्मनः
ಅದ್ವಿತೀಯ ಬ್ರಹ್ಮ ಸ್ವರೂಪೇಣ ನಿರ್ಧಾರಣಮೇವ. ವಿದ್ಯಾನಾಮ ಆತ್ಮನಃ ಸ್ವರೂಪ ನಿರ್ಧಾರಣಂ, ಅವಿದ್ಯಾನಾಮ ಆತ್ಮಾನಾತ್ಮನೋಃ ಅವಿವೇಕೇನ ಅನ್ಯಥಾ ಗ್ರಹಣಮೇವ ಇತಿ ದರ್ಶಯಿತ್ವಾ ಇತಿ ವಿಷಯದಯಿತುಮೇವ ವಿಶದಯಿತುಂ ಸ್ಪಷ್ಟೀಕರ್ತುಮೇವ ಭಗವತಃ ಶಂಕರಸ್ಯ ಭಾಷ್ಯ ಸಂದರ್ಭಃ. ಸಮೀಚೀನಂ ವಾಕ್ಯಂ. किमर्थं भगवान शंकरः प्रारंभे पीठिकायां अध्यासभाष्यं लिखितवान् इति पृष्टे इदमेव उत्तरं. सकल शास्त्रोपोद्घात रूपः इदम् अध्यासभाष्यं न केवलं ब्रह्मसूत्र भाष्यस्य उपोद्घात रूपं किन्तु सकल शास्त्रोपोद्घात रूपः. अस्यां पृथिव्यां यावन्ति शास्त्राणि विद्यन्ते सर्वाणि शास्त्राणि अविद्यां पुरस्कृत्य एव प्रवृत्तानि. अविद्यायां निवृत्तायां सत्यां परस्मिन् ब्रह्मणि सच्चिदानंद स्वरूपे अद्वितीये स्वरूपे ज्ञाते सति नैव व्यवहारः नैव शास्त्रञ्च सर्वं ब्रह्मैव भवति. तथा च व्याख्यातम् अस्माभिः इति सर्वं शिवम्. अस्माभिः सच्चिदानंदेन्द्र सरस्वती श्रीचरणैः उच्यते. अस्माभिः अध्यास भाष्यं यथाशक्ति सम्यक् व्याख्यातमस्ति. यदि मुमुक्षवः साधकाः परमार्थतः तत्त्व जिज्ञासवः एतां सद्गुरुचरणैः रचितां सुगमां व्याख्यां सम्यक् अध्ययनं कुर्वन्ति अवश्यमेव तेषां मनसि ब्रह्मज्ञानोदयः भवति. ब्रह्मज्ञाने उदिते सति ते कृतार्थाः भवन्ति. अज्ञानं सम्पूर्णतया बाधितं भवति इत्युक्त्वा अस्य उपन्यासस्य समाप्तिं कर्तुमिच्छामि. अन्ते च श्रीचरणैः 4 श्लोकाः रचिताः सन्ति. एकं श्लोकं पठामि. एकं तत्त्वं यदि सकलं दृश्यते श्रूयते वा सत्यं सत्यं त्वमसि तदिति श्रावयद्वेदवाक्यं भाष्यव्याख्यां विमृश सुगमाम्येतदर्थावगत्यै मूला विद्यां जहिः विततां सच्चिदानन्ददृष्ट्या इति श्रीमत्पूज्यपाद शंकर भगवच्चरण निरंतर स्मरण परिचयावाप्त वेदांत प्रवेशेन श्री श्री सच्चिदानंदेन्द्र सरस्वती भिक्षुणा निर्मिता सुगमाख्या व्याख्या समाप्ति भगवतम्. ओम तत्सत्. ब्रह्मनिष्ठाय विद्महे संयमीन्द्राय धीमहि तन्नः सच्चिदानन्दः प्रचोदयात्. नमो नमः सद्गुरुपादुकाभ्याम्. श्री श्री सच्चिदानंदेन्द्र सरस्वती सद्गुरु प्रसादेन ज्ञान भक्ति वैराग्य सिद्धिरस्तु. अध्यास भाष्यार्थ अवबोधः भवतु. ओम शांति शांति शांति. अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः. सूत्रभाष्य प्रणेतारो वेदान्ताब्ज प्रभाकरो वन्दे परस्परात्मानो बादरायण शंकरो.
बादरायण शङ्करो तद्वज्जीवत्वं ब्रह्मणि तद्वज्जीवत्वं तद्वज्जीवत्वं ब्रह्मणि तद्वज्जीवत्वं तद्वज्जीवत्वं ब्रह्मणि तद्वज्जीवत्वम् यद्वत्तो ये चन्द्रद्वित्वं यद्वन्मुकुरे प्रतिबिम्बत्वं यद्वत्तो ये चन्द्रद्वित्वं यद्वन्मुकुरे प्रतिबिम्बत्वं तद्वज्जीवत्वं ब्रह्मणि तद्वज्जीवत्वम् काणो यद्वत् नररूपत्वं भानुकरे यद्वत्तोयत्वं स्थाणो यद्वत् नररूपत्वं भानुकरे यद्वत्तोयत्वं तद्वज्जीवत्वं ब्रह्मणि तद्वज्जीवत्वम् शुक्तौ यद्वत् रजतमयत्वं रज्ज्वौ यद्वत् प्रणिदेगत्वं शुक्तौ यद्वत् रजतमयत्वं रज्ज्वौ यद्वत् प्रणिदेगत्वं तद्वज्जीवत्वं ब्रह्मणि तद्वज्जीवत्वम् परमहंस गुरुणा परमहंस करुणाद्वय विद्या फणिताधिकृता मायाविद्या परमहंस करुणाद्वय विद्या फणिताधिकृता मायाविद्या परमहंस गुरुणाद्वय विद्या फणिताधिकृता मायाविद्या तद्वज्जीवत्वं ब्रह्मणि तद्वज्जीवत्वम्